ॐ गङ्गणपतय नमः श्रीगणेशस्तोत्र नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः देहाय अनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः चराचरमयायैव चराचरविवर्जित योगशान्तिप्रदात्रेते सदा स्वरूपिणे अनादये गणेशाय श्रीमध्यन्तस्वरूपिणे आदिमध्यन्तहीनाय विघ्नेशाय नमो नमः सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः विनायकाय सर्वेषां नायकाय विशेषतः ढुण्डिराजाय हैरम्बभक्तिशाय नमो नमः सृष्टिकर्ते सृष्टिहर्ते पालकाय नमो नमः त्रिभिर्हिनाय देवेश गुणेशाय नमो नमः कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मकर्माधीनाय लम्बोदर नमस्तु ते योगेशाय च योगीभ्यो योगदाय गजानन सदा शान्तिगणायैव ब्रह्मभूताय ते नमः किं स्तौमि गणनाथं त्वं सदा ब्रह्म पतिं प्रभो अतश्च प्रणमामि त्वं तेन तुष्टो भव प्रभो धन्याहं कृतकृत्याहं सफलो मे भवो भवत् धन्यो मे जनकौनाथ यया दृष्टौ गजाननस्तुतवती सा तं भक्तियुक्तेन न चेतसा शाश्रुयुक्ता बभूवात् बाष्पकण्ठायुधिष्ठिर